ॐ केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, हृषीकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, अधोक्षजाय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः। गोपीचन्दनपापघ्न विष्णुदेहसमुद्भव, चक्राङ्कितनमस्तेऽस्तु धारणान्मुक्तिदो भव। ॐ केशवाय नमः, नारायणाय नमः, माधवाय नमः, गोविन्दाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, हृषीकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, सुदर्शनमहाज्वालकोटिसूर्यसमप्रभा, अज्ञानान्धस्य मे नित्यं विष्णोर्मार्गं प्रदर्शय। सुदर्शनमहाज्वालकोटिसूर्यसमप्रभा, अज्ञानान्धस्य मे नित्यं विष्णोर्मार्गं प्रदर्शय। सुदर्शनमहाज्वालकोटिसूर्यसमप्रभा, अज्ञानान्धस्य मे नित्यं विष्णोर्मार्गं प्रदर्शय। पाञ्चजन्यनिजध्वानध्वस्तपातकसञ्चय, पाहि मां पापिनं घोरसंसारार्णवपातिनम्। पाञ्चजन्यनिजध्वानध्वस्तपातकसञ्चय, पाहि मां पापिनं घोरसंसारार्णवपातिनम्। ब्रह्माण्डभुवनारम्भमूलस्तम्भो गदाधर, कौमोदकीकरे यस्य तं नमामि गदाधरम्। ब्रह्माण्डभुवनारम्भमूलस्तम्भो गदाधर, कौमोदकीकरे यस्य तं नमामि गदाधरम्। संसारभयभीतानां योगिनामभयप्रदम्, पद्महस्तेन यो देवो योगीशं तं नमाम्यहम्। नारायण नमस्तेऽस्तु नाममुद्राङ्कितं नरम्, दृष्ट्वैव लभते मुक्तिं चाण्डालो ब्रह्मघातकः। नारायण नमस्तेऽस्तु नाममुद्राङ्कितं नरम्, दृष्ट्वैव लभते मुक्तिं चाण्डालो ब्रह्मघातकः। नारायण नमस्तेऽस्तु नाममुद्राङ्कितं नरम्, दृष्ट्वैव लभते मुक्तिं चाण्डालो ब्रह्मघातकः। नारायण नमस्तेऽस्तु नाममुद्राङ्कितं नरम्, दृष्ट्वैव लभते मुक्तिं चाण्डालो ब्रह्मघातकः।
ॐ केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, हृषीकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, अधोक्षजाय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः। प्रणवस्य परब्रह्म ऋषिः परमात्मा देवता दैवी गायत्री छन्दः सप्तानां व्याहृतीनां विश्वामित्रजमदग्निभरद्वाज गौतम अत्रि वसिष्ठ कश्यपार्षयः अग्निवायु आदित्य बृहस्पति वरुण इन्द्र विश्वे देवा देवताः गायत्री उष्णिक् अनुष्टुप् बृहति पङ्क्ति त्रिष्टुप् जगत्यः छन्दांसि गायत्री शिरसः प्रजापतिः ऋषिः ब्रह्म अग्निवायु आदित्या देवताः यजुः छन्दः प्राणायामे विनियोगः ॐ भूः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः सुवरोम् श्री गोविन्द गोविन्द श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य आद्यब्रह्मणः द्वितीयपरार्धे श्रीश्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमचरणे भरतवर्षे भरतखण्डे जम्बूद्वीपे दण्डकारण्ये देशे गोदावर्याः दक्षिणे तीरे शालिवाहनशके बौद्धावतारे रामक्षेत्रे अस्मिन् वर्तमाने चान्द्रमानेन संवत्सरे अयने ऋतौ मासे पक्षे तिथौ वासरे नक्षत्रे योगे करणे एवं गुणविशेषणविशिष्टायां शुभतिथौ श्रीमुख्यप्राणान्तर्गत श्रीविष्णुप्रेरणया श्रीविष्णुप्रीत्यर्थं प्रातः सन्ध्योपास्तिं करिष्ये। आपोहिष्ठेति तृचस्य अम्बरीषः सिन्धुद्वीपर्षिः आपो देवता गायत्री छन्दः मार्जने विनियोगः ॐ आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्मथ आपो जनयथाचनः सूर्यश्चेति मन्त्रस्य हिरण्यगर्भर्षिः
सूर्यमन्युमन्युपतिरात्रयो देवताः प्रकृतिश्छन्दः मन्त्राचमने विनियोगः ॐ सूर्यश्च मामन्युश्च मन्युपतयश्च मन्युकृतेभ्यः पापेभ्यो रक्षन्ताम् यद्रात्र्या पापमकार्षम् मनसा वाचा हस्ताभ्याम् पद्भ्यामुदरेण शिश्ना रात्रिस्तदवलुम्पतु यत्किञ्च दुरितम् मयि इदमहम् माममृतयोनौ सूर्ये ज्योतिषि जुहोमि स्वाहा ॐ केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः हृषीकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः आपोहिष्ठेति न वर्चस्य सूक्तस्य आम्बरीषः सिन्धुद्वीपर्षिः आपो देवता गायत्री छन्दः पञ्चमी वर्धमाना सप्तमी प्रतिष्ठा अन्त्ये द्वे अनुष्टुभौ मार्जने विनियोगः ॐ आपोहिष्ठा मायो भुवस्तान ऊर्जे दधातन महेरणा आयचक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनाः उशतीरेव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनयथाचनः शन्नो देवीरभिष्टय आपो भवन्तु पीतये शंयोरभिस्रवन्तु नः ईशानावार्याणाम् क्षयन्तीश्चर्षणीनाम् अपोया आचामि भेषजम् अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषजा अग्निम् च विश्वशम्भुवम् आपः प्रणीतभेषजम् वरोथम् तन्वे मम ज्योक्च सूर्यम् दृशे इदमा आपः प्रवाहत यत्किञ्च दुरितम् मयि यद्वाहमाभिदुद्रोह यद्वा आशेप उतानृतम् आपो अद्यान्वाचारिषं रसेन समगस्महि पयस्वानग्न आगहितं मा संसृज वर्चसा ससृषीरित्यस्य आपो देवता अनुष्टुप्छन्दः मार्जने विनियोगः ससृषीस्तदापसो दिवानक्तम् च ससृषीः वरेण्यक्रतोरहमा देवीरवसे हुवे ऋतम् चेति तृचस्य अघमर्षणऋषिः भाववृत्तो देवता अनुष्टुप्छन्दः पापपुरुषविसर्जने विनियोगः ॐ
ऋतञ्च सत्यञ्चाभीद्धात्तपसोऽध्यजायत ततो रात्र्याजायत ततः समुद्रो अर्णवः समुद्रादर्णवादधी संवत्सरो अजायत अहोरात्राणि विदधद्विश्वस्य मिषतो वशी सूर्याचन्द्रमसो धाता यथा पूर्वमाकल्पयत् दिवं च पृथिवीं चान्तरिक्षमथो स्वाहा ॐ केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः हृषीकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः। प्रणवस्य परब्रह्म ऋषिः परमात्मा देवता दैवी गायत्री छन्दः सप्तानां व्याहृतीनां विश्वामित्रजमदग्निभरद्वाज गौतम अत्रि वसिष्ठ कश्यपार्षयः अग्निवायु आदित्य बृहस्पति वरुण इन्द्र विश्वे देवा देवताः गायत्री उष्णिक् अनुष्टुप् बृहति पङ्क्ति त्रिष्टुप् जगत्यः छन्दांसि गायत्री शिरसः प्रजापतिः ऋषिः ब्रह्म अग्निवायु आदित्या देवताः यजुः छन्दः प्राणायामे विनियोगः ॐ भूः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः सुवरोम् प्रणवस्य परब्रह्म ऋषिः परमात्मा देवता दैवी गायत्री छन्दः व्याहृतीनां प्रजापतिऋषिः अग्निवायुसूर्या देवताः गायत्री उष्णिगनुष्टुभश्छन्दांसि गायत्र्या विश्वामित्रऋषिः सविता देवता गायत्री छन्दः प्रातरर्घ्यप्रदाने विनियोगः ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सूर्यनारायणाय इदमर्घ्यं समर्पयामि दत्तं न मम हृदयस्थातु गायत्री हृद्गुहामुखनिःसृता हत्वा ह्यादित्यशत्रूंश्च विशस्व हृदयं मम आसावादित्यो ब्रह्मा केशवं तर्पयामि नारायणं तर्पयामि माधवं तर्पयामि
गोविन्दं तर्पयामि विष्णुं तर्पयामि मधुसूदनं तर्पयामि त्रिविक्रमं तर्पयामि वामनं तर्पयामि श्रीधरं तर्पयामि हृषीकेशं तर्पयामि पद्मनाभं तर्पयामि दामोदरं तर्पयामि सूर्यं तर्पयामि चन्द्रं तर्पयामि अंगारकं तर्पयामि बुधं तर्पयामि बृहस्पतिं तर्पयामि शुक्रं तर्पयामि शनैश्चरं तर्पयामि राहुं तर्पयामि केतुं तर्पयामि ॐ केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः हृषीकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः प्रणवस्य परब्रह्म ऋषिः परमात्मा देवता दैवी गायत्री छन्दः सप्तानां व्याहृतीनां विश्वामित्रजमदग्निभरद्वाजगौतम अत्रि वसिष्ठकश्यपार्षयः अग्निवायु आदित्य बृहस्पति वरुण इन्द्र विश्वे देवा देवताः गायत्री उष्णिक् अनुष्टुप् बृहति पङ्क्ति त्रिष्टुप् जगत्यः छन्दांसि गायत्री शिरसः प्रजापतिः ऋषिः ब्रह्म अग्निवायु आदित्या देवताः यजुः छन्दः प्राणायामे विनियोगः ॐ भूः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः सुवरोम् अपसर्पन्त्वित्यस्य वामदेवः भूतान्यनुष्टुप् भूतोच्चाटने विनियोगः अपसर्पन्तु ते भूता ये भूता भुवि संस्थिताः ये भूता विघ्नकर्तारस्ते नश्यन्तु शिवाग्नया अपक्रामन्तु ये भूताः क्रूराश्चैव तु राक्षसाः ये चात्र निवसन्त्येव देवता भुवि सन्ततम् तेषामप्यविरोधेन ब्रह्मकर्म समारभे पृथ्वीति मन्त्रस्य मेरुपृष्ठऋषिः कूर्मो देवता सुतलं छन्दः आसने विनियोगः पृथ्वीत्वया धृता लोका देवि त्वं विष्णुना धृता त्वं च धारय मां देवि पवित्रं कुरु चासनम् मां च पूतं कुरु धरे नतोऽस्मि त्वां सुरेश्वरि आसने सोममण्डले कूर्मस्कन्धे उपविष्टोऽस्मि अनन्तासनाय नमः प्रणवस्य परब्रह्म ऋषिः परमात्मा देवता दैवी गायत्री छन्दः सप्तानां व्याहृतीनां
विश्वामित्रजमदग्निभरद्वाजगौतम अत्री वसिष्ठकश्यपार्षयः अग्निवायु आदित्य बृहस्पति वरुण इन्द्र विश्वे देवा देवताः गायत्री उष्णिक् अनुष्टुप् बृहति पङ्क्ति त्रिष्टुप् जगत्यः छन्दांसि गायत्री शिरसः प्रजापतिः ऋषिः ब्रह्म अग्निवायु आदित्या देवताः यजुः छन्दः प्राणायामे विनियोगः ॐ भूः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवः सुवरोम् तत्सवितुः अङ्गुष्ठाभ्याम् नमः वरेण्यम् तर्जनीभ्याम् नमः भर्गो देवस्य मध्यमाभ्याम् नमः धीमहि अनामिकाभ्याम् नमः धियो यो नः कनिष्ठिकाभ्याम् नमः प्रचोदयात् करतलकरपृष्ठाभ्याम् नमः तत्सवितुः हृदयाय नमः वरेण्यं शिरसे स्वाहा भर्गो देवस्य शिखायै वषट् धीमहि कवचाय हुं धियो यो नः नेत्राभ्याम् वौषट् प्रचोदयात् अस्त्राय फट् भूर्भुवः स्वरोम् इति दिग्बन्धः आगच्छ वरदे देवि जपे मे सन्निधौ भव गायन्तम् त्रायसे यस्माद् गायत्री त्वम् ततः स्मृता प्रणवस्य परब्रह्म ऋषिः परमात्मा देवता दैवी गायत्री छन्दः व्याहृतीनाम् प्रजापतिः ऋषिः अग्निवायुसूर्या देवताः गायत्री उष्णिक् अनुष्टुभश्छन्दांसि गायत्र्या विश्वामित्र ऋषिः सविता देवता गायत्री छन्दः जपे विनियोगः ध्येयः सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासनसन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्मयवपुर्धृतशङ्खचक्रः रक्तो वर्णः अग्निः मुखम् ब्रह्मा शिरः विष्णुः हृदयम् रुद्रो ललाटः पृथिवी कुक्षिः त्रैलोक्यम् चरणाः प्राणापानव्यानोदानसमाना सप्राणा श्वेतवर्णा साङ्ख्यायनसगोत्रा गायत्री सावित्री सरस्वती चतुर्विंशत्यक्षरा त्रिपदा षट्कुक्षिः पञ्चशीर्षोपनयने विनियोगः सवितृनामकः श्रीलक्ष्मीनारायणप्रेरणया सवितृनामकः श्रीलक्ष्मीनारायणप्रीत्यर्थम् यथाशक्ति गायत्री मन्त्रजपम् करिष्ये। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यम्
भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। प्रणवस्य परब्रह्मर्षिः परमात्मा देवता दैवी गायत्री छन्दः सप्तानां व्याहृतीनां विश्वामित्रजमदग्निभरद्वाजगौतम अत्रि वसिष्ठकश्यपार्षयः अग्निवायु आदित्य बृहस्पति वरुण इन्द्र विश्वे देवा देवताः गायत्री उष्णिक् अनुष्टुप् बृहति पङ्क्ति त्रिष्टुप् जगत्यः छन्दांसि गायत्री शिरसः प्रजापतिः ऋषिः ब्रह्म अग्निवायु आदित्या देवताः यजुः छन्दः प्राणायामे विनियोगः। ॐ भूः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः सुवरोम् तत्सवितुः अङ्गुष्ठाभ्यां नमः वरेण्यं तर्जनीभ्यां नमः भर्गो देवस्य मध्यमाभ्यां नमः धीमहि अनामिकाभ्यां नमः धियो यो नः कनिष्ठिकाभ्यां नमः प्रचोदयात् करतलकरपृष्ठाभ्यां नमः। तत्सवितुः हृदयाय नमः वरेण्यं शिरसे स्वाहा भर्गो देवस्य शिखायै वषट् धीमहि कवचाय हुं धियो यो नः नेत्राभ्यां वौषट् प्रचोदयात् अस्त्राय फट् भूर्भुवः स्वरोम् इति दिग्बन्धः। ध्येयः सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासनसन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्मयवपुर्धृतशङ्खचक्रः रक्तो वर्णः अग्निः मुखम्
ब्रह्मा शिरः विष्णुः हृदयम् रुद्रो ललाटः पृथिवी कुक्षिः त्रैलोक्यम् चरणाः प्राणापानव्यानोदानसमाना सप्राणा श्वेतवर्णा साङ्ख्यायनसगोत्रा गायत्री सावित्री सरस्वती चतुर्विंशत्यक्षरा त्रिपदा षट्कुक्षिः पञ्चशीर्षोपनयने विनियोगः अनेन प्रातः सन्ध्याङ्गगायत्रीमन्त्रजपेन सवित्रन्तर्गत भारतीरमणमुख्यप्राणान्तर्गत श्रीलक्ष्मीनारायणः प्रीयताम् प्रीतो भवतु। श्रीकृष्णार्पणमस्तु। जातवेदस इत्यस्य मन्त्रस्य कश्यपर्षिः जातवेदा अग्निर्देवता त्रिष्टुप्छन्दः सन्ध्योपस्थाने विनियोगः। ॐ जातवेदसे सुनवामसो मामराति यतो निदाहाति वेदाः स नः पर्षदति दुर्गाणि विश्वा आनावेव सिन्धुम् दुरितात्यग्निः तच्छंयोः शंयुर्विश्वे देवाः शक्वरी उपस्थाने विनियोगः। ॐ तच्छंयोरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगातु भेषजम् शन्नो अस्तु द्विपदे चतुष्पदे। नमो ब्रह्मण इत्यस्य प्रजापतिः ऋषिः विश्वे देवा देवताः जगति छन्दः प्रदक्षिणे विनियोगः। ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नम ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि। ॐ नमः प्राच्यै दिशेयाश्च देवता एतस्याम् प्रतिवसन्त्येताभ्यश्च नमः। ॐ नमो दक्षिणायै दिशेयाश्च देवता एतस्याम् प्रतिवसन्त्येताभ्यश्च नमः। ॐ नमः प्रतीच्यै दिशेयाश्च देवता एतस्याम् प्रतिवसन्त्येताभ्यश्च नमः। ॐ नम उदीच्यै दिशेयाश्च देवता एतस्याम् प्रतिवसन्त्येताभ्यश्च नमः। ॐ नम ऊर्ध्वायै दिशेयाश्च देवता एतस्याम् प्रतिवसन्त्येताभ्यश्च नमः। ॐ नमोऽधरायै दिशेयाश्च देवता एतस्याम् प्रतिवसन्त्येताभ्यश्च नमः। ॐ नमो वान्तरायै दिशेयाश्च देवता एतस्याम् प्रतिवसन्त्येताभ्यश्च नमः। सन्ध्यायै नमः सावित्र्यै नमः गायत्र्यै नमः सरस्वत्यै नमः सर्वाभ्यो देवताभ्यो नमः देवीभ्यो नमः ऋषिभ्यो नमः गुरुभ्यो नमः मातृभ्यो नमः पितृभ्यो नमः आचार्येभ्यो नमः कामोकार्षीन्मन्युरकार्षीन्नमो नमः। यां सदा सर्वभूतानि स्थावराणि चराणि च सायं प्रातर्नमस्यन्ति सा मा सन्ध्याभिरक्षतु सा मा सन्ध्याभिरक्षत्वों नमो नमः। ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनः ब्रह्मण्यः पुण्डरीकाक्षो ब्रह्मण्यो विष्णुरच्युतः नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः।
क्षीरेण स्नापिते देवि चन्दनेन विलेपिते बिल्वपत्रार्चिते देवि दुर्गेऽहं शरणं गतः श्रीदुर्गेऽहं शरणं गत ॐ नमो नमः। आकाशात् पतितं तोयं यथा गच्छति सागरम् सर्वदेव नमस्कारः केशवं प्रति गच्छति। उत्तम इत्यस्य वामदेवर्षिः गायत्री देवता अनुष्टुप् छन्दः गायत्र्युद्वासने विनियोगः। उत्तमे शिखरे जाते भूम्यां पर्वतमूर्धनि ब्राह्मणे एभ्योऽभ्यनुज्ञाता गच्छ देवि यथा सुखम् गच्छ देवि यथा सुखमो नमो नमः। स्तुतो मया वरदा वेदमाता प्रचोदयन्ती पवने द्विजाता आयुः पृथिव्यां द्रविणं ब्रह्मवर्चसं मह्यं दत्त्वा प्रजातुं ब्रह्मलोकम्। सर्ववेदेषु यत्पुण्यं सर्वतीर्थेषु यत्फलम् तत्फलं समवाप्नोति स्तुत्वा देवं जनार्दनम्। वासनाद्वासुदेवोऽसि वासितं ते जगत्त्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। भद्रं न इत्यस्य इन्द्रो विमदर्षिः अग्निर्देवता विराट्छन्दः शान्त्यर्थे जपे विनियोगः। ॐ भद्रं नो अपि वातयमनाः ॐ शान्तिः शान्तिः शान्तिः। सर्वारिष्टशान्तिरस्तु समस्तमङ्गलावाप्तिरस्तु। चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु। गोत्रोत्पन्नोऽहं शर्मा अहं ऋग्वेदस्य आश्वलायनसूत्रानुयायी शाकलशाखाध्यायी नाम शर्मा अहं भो अभिवादये। यस्य स्मृत्या च नामोक्त्या तपःसन्ध्याक्रियादिषु न्यूनं सम्पूर्णतां ज्ञाति सद्यो वन्दे तमच्युतम्। मन्त्रहीनं क्रियाहीनं भक्तिहीनं रमापते यत्कृतं तु मया देव परिपूर्णं तदस्तु मे। अनेन प्रातः सन्ध्यावन्दनेन भगवान् श्रीमन्मध्वाचार्याणां हृत्कमलमध्यनिवासी अनन्तकल्याणगुणगणपरिपूर्णः सच्चिदानन्दात्मकः सर्वकर्मकर्ता सर्वकर्मकारयिता सर्वकर्मफलभोक्ता सर्वकर्मफलभोजयिता सर्वकर्मप्रेरकः क्षीराब्धिशायी सवितृनामकः श्रीलक्ष्मीनारायणः प्रीयतां सुप्रीतो वरदो भवतु। श्रीकृष्णार्पणमस्तु। ॐ केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः हृषीकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः
अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः। ॐ केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः हृषीकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः। अज्ञान इति मन्त्रस्य श्यावाश्व आत्रेयः सविता गायत्री जपस्थानप्रोक्षणे विनियोगः। अद्यानो देवसवितः प्रजावत्सावीः सौभागम् परा दुःस्वप्न्यम् सुवा विश्वा आनि देवसवितर्दुरितानि परा सुव यद्भद्रम् तन्न आसुव यदक्षरपदभ्रष्टम् मात्राहीनम् च यद्भवेत् तत्सर्वम् क्षम्यताम् देवनारायण नमोऽस्तु ते। मध्ये मध्ये मन्त्रतन्त्रकर्मलोपप्रायश्चित्तार्थम् नामत्रयमन्त्रजपम् करिष्ये। अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युतानन्तगोविन्देभ्यो नमो नमः। नाहं कर्ता हरिः कर्ता तत्पूजा कर्म चाखिलम् तथापि मत्कृता पूजा तत्प्रसादेन नान्यथा तद्भक्तिस्तत्फलम् मह्यम् तत्प्रसादः पुनः पुनः कर्मन्यासो हरावेवम् विष्णोस्तृप्तिकरः सदा। इदम् ज्ञानम् हरेः पूजा हरेरेवोदितम् सदा हर्यधीनम् च सर्वत्र एवम् न्यासो हरौ स्मृतः।